श्रीमद् वाल्मीकि रामायणं सुंदरकांडं सर्गं 6। स निकामं विमानेषु विष्णकामरूपदृक् विचचार पुनर्लंगां लागवेन समन्वितः आससादाद लक्ष्मीवान् राक्षसेन्द्रनिवेशनं प्राकारेणार्कवर्णेन बास्वरेनाभिसंवृतं रक्षितं राक्षसैर्गोरैः सिंहैरिव महद्वनं समीक्षमानो भवनं चकाशे कपिकुञ्जरः रूप्यगोपहितैश्चित्रैस्तोरणैर्हेमभूषितैः विचित्राभिश्च कक्ष्याभिर्द्वारैश्च रुचिरैर्वृतम् गजास्थितैर्महामात्रैश्चुरैश्च विगतश्रमैः उपस्थितमसंहार्यैः हयैर्स्यन्दनयायिभिः सिंहव्याकृतनुत्राणैर्दान्तकाञ्चनराजतैः घोषवद्भिर्विचित्रैश्च सदा विचरितं रथैः बहुरत्नसमाकीर्णं परार्ध्यासनभाजनं महारथसमावासं महारथमहास्वनं दृश्यैश्च परमोदारैस्तैस्तैश्च मृगभक्षिभिः विविधैर्बहुसाहस्रैर्परिपूर्णं समन्ततः विनीतैरन्तपालैश्च रक्षोभिश्च सुरक्षितं मुख्याभिश्च वरस्त्रीभिः परिपूर्णं समन्ततः मुदितप्रमदारत्नं राक्षसेन्द्रनिवेशनं वराभरणसम्भ्रादैस्समुद्रस्वननिस्वनं तत्राजगुणसम्पन्नं मुख्यैश्चागुरुचन्दनैः महाजनैः समाकीर्णं सिंहैरिव महद्वनं भेरिमृदङ्गाभिरुतं शङ्खघोषनिनादितं नित्यार्चितं पर्वहुतं पूजितं राक्षसैः सदा समुद्रमिव गम्भीरं समुद्रमिव निस्वनं महात्मनो महात्वेष्म महारत्नपरिच्छतं महारत्नसमाकीर्णं ददर्श स महाकविः विराजमानं वपुषा गजाश्वरथसंकुलं लङ्गाभरणमित्येव सोमन्यतमहाकविः चचार हनुमांस्तत्र रावणस्य समीपतः गृहात् गृहं राक्षसानाम् उद्यानानि च वानरः वीक्षमानो ह्यसंत्रस्तः प्रसादांश्च चचारसः अवप्लुत्य महावेहः प्रहस्तस्य निवेशनं ततोऽन्यत्पुप्लुवेवेश्म महापार्श्वस्य वीर्यवान् हतमेघप्रदीकाशं कुम्भकर्णनिवेशनं विभीषणस्य च तथा पुप्लुवे स महाकपिः महोदरस्य च गृहं विरूपाक्षस्य चैव हि विद्युज्जिह्वस्य भवनं विद्युन्मालेस्तथैव च वज्रदंष्ट्रस्य च तथा पुप्लुवे स महाकपिः सुगस्य च महातेजाः सारणस्य च धीमतः तथा चेन्द्रजितो वेश्म जगामहरियूदपः जम्बुमालेः सुमालेश्च जगामहरिसत्तमः रश्मिकेतोश्च भवनं सूर्यशत्रोस्तथैव च वज्रकायस्य च तथा पुप्लुवे स महाकपिः
धूम्राक्षस्य च संपादेर् भवनं मारुतात्मजः विद्युत्रूपस्य भीमस्य गणस्य विगणस्य च शुकनासस्य वक्रस्य शटस्य विकटस्य च ब्रह्मकर्णस्य तंष्ट्रस्य रोमशस्य च रक्षसः युद्धोन्मत्तस्य मत्तस्य त्वजग्रीवस्य नादिनः विद्युज्जिह्वेन्द्रजिह्वानां तथा हस्तिमुहस्य च करालस्य पिशाचस्य शोणिताक्षस्य चैव हि क्रममानक्रमेणैव हनुमान् मारुतात्मजः तेषु महार्हेषु भवनेषु महायशाः तेषां ऋद्धिमतां धृद्धिं ददर्श स महाकपिः सर्वेषां समतिक्रम्य भवनानि समन्ततः हाससादातलक्ष्मीवान् राक्षसेन्द्रनिवेशनं रावणस्योपशायिन्यो ददर्श हरिसत्तमः विचरन् हरिशार्दूलो राक्षसीर्विकृतेक्षणाः शूलमुद्गरहस्ताश्च शक्तितोमरधारिणीः ददर्श विविधान् कुल्मांस् तस्य रक्षः पतेर्गृहे राक्षसांश्च महाकायान् नानाप्रहरणोद्यतान् रक्तान् श्वेतान् सितांश्चैव ह्रींश्चापि महाजवान् कुलीनान् रूपसम्पन्नान् गजान् परगजारुजान् निष्ठितान् गजशिक्षायाम् ऐरावदसमान्युधि निहन्तॄन् परसैन्यानां गृहे तस्मिन् ददर्श सः शरतश्च यदा मेघान् श्रवतश्च यदा गिरीन् मेघसन्ततिनिर्घोषान् दुर्दर्शान् समरे परैः सहस्रं वाहिनीस्तत्र जाम्बूनदपरिष्कृताः हेमजालपरिच्छन्नाः तरुणादित्यसन्निभाः ददर्श राक्षसेन्द्रस्य रावणस्य निवेशने शिबिका विविधाकारास्सकबिं मारुतात्मजः लतागृहाणि चित्राणि चित्रशालागृहाणि च क्रीडागृहाणि चान्यानि दारुपर्वतकानपि कामस्य गृहकं रम्या दिवं गृहकमेव च समन्दरगिरिप्रख्यं मयूरस्थानसङ्कुलं ध्वजयष्टिभिराकीर्णं ददर्शपवनोत्तमम् अनन्तरत्नसङ्कीर्णं निधिजालं समावृतं धीरनष्टितकर्मान्तं गृहं भूतपतेरिव अर्चिभिश्चापि रत्नानां तेजसा रावणस्य च वीरराजा तदत्वेष्म रश्मिमानिव रश्मिभिः जाम्बूनदमयान्येव शयनान्यासनानि च भाजनानि च मुख्यानि ददर्श हरियूदपः मद्वासवकृतक्लेदं मणिभाजनसङ्कुलं मनोरममनस्बादं कुबेरभवनं यथा नूपुराणां च घोषेण काञ्जीनां निनदेन च मृदङ्गतलघोषैश्च घोषवद्भिर्विनादितं प्रासादसंकादयुतं स्त्रीरत्नशतसङ्कुलं सुव्यूढकक्ष्यं हनुमान् प्रविवेशमहागृहम् इति श्रीमद्रामायणे सुन्दरकाण्डे षष्ठः सर्गः।